மங்களே மங்களாதாரி மாங்கல்யே மங்கள பிரதி மங்களார்த்தம் மங்களே சி மாங்கல்யம் தேஹி குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று நிறைந்த வெள்ளிக்கிழமையுடன் கூடிய அக்ஷய திருத்தியை நன்னாள் அக்ஷயம் என்றால் மேன்மேலும் வளர்வது வேதத்தில் உள்ள அதிசூக்ம மந்திரமான மகாலட்சுமி ஸ்தவம் என்னும் இந்த வைபவ லட்சுமி ஸ்தோத்திரத்தை இந்த நன்னாளில் பாராயணம் செய்வதால் நமது இல்லத்தில் செல்வச்செழிப்பு செழிப்பு ஏற்படும் பொன் பொருள் ஆபரண சேரும் யோகம் உண்டாகும் வந்த செல்வம் நிலையாக தங்கும் அன்னை மகாலட்சுமி நமது இல்லத்தில் நிரந்தர வாசம் செய்வாள் வாழ்வின் பதினாறு பேர்களோடு அஷ்டலட்சுமிகள் தரும் எட்டு ஐஸ்வர்யங்களையும் சேர்த்து தன்னை வணங்குபவர்களுக்கு அருபவள் தான் ஸ்ரீ வைபவலட்சுமி முழுமையான பக்தியோடு அன்னை வைபவலட்சுமி வழிபட்டால் நமது சங்கடங்களை நீங்கி சகல ஐஸ்வர்யங்களையும் தருவாள் ஸ்ரீ மகாலட்சுமியின் அம்சமான ஸ்ரீ வைபவலட்சுமி பூஜிப்பதால் கேட்டது கிடைக்கும் நினைத்தது நடக்கும் இந்த நன்னாளில் அன்னை மகாலட்சுமியை வணங்கி வைபவ லட்சுமி ஸ்தோத்திரத்தை பாராயணம் செய்யலாம் श्री महालक्ष्मीस्तवम् अथवा अर्चना स्तोत्रम् श्री पार्वती सरस्वती महालक्ष्मी नमोस्तु ते विष्णुप्रिये महामाये महालक्ष्मी नमोस्तु ते कमले विमले देवी महालक्ष्मी नमोस्तु ते कारुण्यनिलये देवी महालक्ष्मी नमोस्तु ते दारिद्र्यदुःख महालक्ष्मी महालक्ष्मि ते नित्यकल्याणी महालक्ष्मी नमोस्तु ते समुद्रतनये देवी महालक्ष्मी नमोस्तु ते राजलक्ष्मी राज्यलक्ष्मी महालक्ष्मी नमोस्तु ते वीरलक्ष्मी विश्वलक्ष्मी महालक्ष्मी नमोस्तु ते मूकहन्त्रीमन्त्ररूपे महालक्ष्मी नमोस्तु ते महिषासुरसंहर्त्रे महालक्ष्मी नमोस्तु ते मधुकैटभविद्रावे महालक्ष्मीनमोऽस्तु ते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते वैकुण्ठहृदयावासे महालक्ष्मी नमोस्तु ते कक्षीन्द्रवाहने देवी महालक्ष्मी नमोस्तु ते दान्यरूपे धान्यलक्ष्मी महालक्ष्मी नमोस्तु ते स्वर्णरूपे स्वर्णलक्ष्मी महालक्ष्मी नमोस्तु ते वित्तरूपे वित्तलक्ष्मी महालक्ष्मी नमोस्तु ते हरिप्रिये वेदरूपे महालक्ष्मी नमोस्तु ते फलरूपे फलदात्री महालक्ष्मी नमोस्तु ते निस्थुले निर्मले नित्ये महालक्ष्मी नमोस्तु ते रत्नरूपे रत्नलक्ष्मी महालक्ष्मी नमोस्तुते क्षीररूपे क्षीरदात्री महालक्ष्मी नमोस्तु ते वेदरूपे नादरूपे महालक्ष्मी नमोस्तुते प्राणरूपे प्राणमूर्ति महालक्ष्मी नमोऽस्तुते प्रणवानन्दमहसे महालक्ष्मि नमोस्तु ते ब्रह्मरूपे ब्रह्मदात्रि महालक्ष्मि नमोस्तु ते जातवेदस्वरूपिण्यै महालक्ष्मि नमोस्तु ते आधारशल्कनिलये महालक्ष्मी नमोऽस्तु ते सुषुम्णा सुषिरान्तस्ते महालक्ष्मि नमोऽस्तु ते योगानन्दप्रदायिन्यै महालक्ष्मि ते देवी महालक्ष्मी नमोस्तु ते सिद्धलक्ष्मि सिद्धरूपे महालक्ष्मी नमोस्तुते। ते सर्वसन्तोषसद्रूपे महालक्ष्मी नमोस्तु ते तुष्टिदे पुष्टिदे देवी महालक्ष्मी नमोस्तु ते राजराजार्चितपदे महालक्ष्मी नमोऽस्तु ते सर्वस्वरूपे दिव्याङ्गी महालक्ष्मी नमोस्तु ते चारित्र्यदिव्यशुद्धाङ्गी महालक्ष्मी नमोस्तु ते वेदगुह्येषु वेदेवी महालक्ष्मी नमोस्तु ते धर्मार्थकामरूपिण्यै महालक्ष्मी नमोस्तुते ते मोक्षसाम्राज्यनिलये महालक्ष्मी नमोस्तु ते सर्वगम्ये सर्वरूपे महालक्ष्मी नमोस्तु ते मोहिनीमोहरूपिण्यै महालक्ष्मी नमोस्तु ते पञ्चभूतान्तरालस्ते महालक्ष्मी नमोस्तु नारायणप्रियतमे महालक्ष्मी नमोस्तुते। ते कारणीकार्यरूपिण्यै महालक्ष्मी नमोऽस्तु ते अनन्ततल्पशयने महालक्ष्मीनमोस्तु ते लोकैकजननी वन्द्ये महालक्ष्मी नमोऽस्तु ते शम्भुरूपे शम्भुमुद्रे महालक्ष्मी नमोस्तु ते ब्रह्मरूपे ब्रह्ममुद्रे महालक्ष्मी नमोस्तुते विश्णु रूपे विष्णु माये महालक्ष्मी आज्ञा चक्राब्ज निलये महालक्ष्मी नमोस्तुते पकाररे पकार त्याबे महालक्ष्मी नमोस्तु ते हृदयाम्बुजदीपाङ्गी महालक्ष्मी नमोस्तु ते विष्णुग्रन्थिविशालाङ्गी महालक्ष्मी नमोस्तु ते आधारमूलनिलये महालक्ष्मी नमोस्तु ते ब्रह्मग्रन्थिप्रकाशाङ्गी महालक्ष्मी नमोस्तु ते कुण्डलीशयनानन्दि महालक्ष्मी नमोऽस्तु ते महा लक्ष्मी नमोस्तु ते प्रकाशस्ते महालक्ष्मी नमोस्तु ते ब्रह्माण्डभाण्ड जननि महालक्ष्मी नमोऽस्तु ते अश्वत्थवृक्षसन्तुष्टे महालक्ष्मीनमोऽस्तु ते कारुण्यपूर्णे श्रीदेवि महालक्ष्मीनमोऽस्तु ते मूर्तित्रयस्वरूपिण्यै महालक्ष्मीनमोऽस्तु ते बाणुमण्डलमध्यस्ते महालक्ष्मीनमोऽस्तु ते सूर्यप्रकाशरूपिण्यै महालक्ष्मीनमोस्तु ते चन्द्रमण्डलमध्यस्ते महालक्ष्मीनमोऽस्तु ते वह्निमण् मण्डलमध्यस्थे महालक्ष्मी नमोस्तु ते पीताम्बरदरे देवी महालक्ष्मी नमोस्तु ते दिव्याभरणशोभाङ्गे महालक्ष्मी नमोस्तु ते ब्रह्मणाराधिते देवि महालक्ष्मी नमोस्तु ते नारसिंहि कृपासिन्धो महालक्ष्मीनमोऽस्तु ते वरदे मङ्गला मान्ये महालक्ष्मी नमोस्तु ते निलयने महालक्ष्मी नमोस्तु ते व्यासादिदिव्याङ्गसम्पूज्ये महालक्ष्मी नमोऽस्तु ते जयलक्ष्मी सिद्धलक्ष्मी महालक्ष्मी नमोस्तु ते राजमुद्रे विष्णुमुद्रे महालक्ष्मी नमोस्तु सर्वार्थ साधके नित्ये महालक्ष्मी नमोस्तु ते हनुमशक्तिसन्तुष्टे महालक्ष्मी नमोस्तु ते महति गीतनादस्ते महालक्ष्मी नमोस्तु ते रतिरूपे रम्यरूपे महालक्ष्मी नमोस्तु ते कामाङ्गिकाम्यजननि महालक्ष्मी नमोस्तु ते सुधापूर्णे सुधारूपे महालक्ष्मी नमोस्तु इन्द्रवन्द्ये देवलक्ष्मी ै महालक्ष्मी नमोस्तु ते अष्टैश्वर्यस्वरूपिण्यै महालक्ष्मी नमोस्तु ते धर्मराजस्वरूपिण्यै महालक्ष्मी नमोस्तु ते रक्षोवरपुरी लक्ष्मी महालक्ष्मी नमोस्तु ते रत्नाकरप्रभारम्ये महालक्ष्मी नमोस्तु ते मरुत्पुरमहानन्दे महालक्ष्मीनमोऽस्तु ते कुबेरलक्ष्मी मातङ्गी महालक्ष्मीनमोस्तु ते ईशानलक्ष्मी सर्वेशी महालक्ष्मी नमोस्तु ते ब्रह्मपीठे महापीठे महालक्ष्मीनमोऽस्तु ते मायापीठस्थिते देवी महालक्ष्मीनमोऽस्तु ते श्रीचक्रवासिनीकन्ये महालक्ष्मी नमोऽस्तु अष्टभैरवस म्पूज्ये महालक्ष्मीनमोऽस्तु ते असिताङ्गपुरीनाथे महालक्ष्मीनमोऽस्तु ते महालक्ष्मी महालक्ष्मीनमोऽस्तु ते बुद्धीन्द्रियादिनिलये महालक्ष्मी नमोऽस्तु ते रोगदारिद्र्यशमणि महालक्ष्मीनमोऽस्तु ते मृत्युसन्तापनाशिन्यै महालक्ष्मीनमोऽस्तु ते पतिप्रिये पतिव्रते महालक्ष्मीनमोस्तु ते चतुर्भुजे कोमलाङ्गि महालक्ष्मी नमोस्तु ते भक्ष्यरूपे भुक्तिदात्री महालक्ष्मी नमोऽस्तु ते सदानन्दमये देवी महालक्ष्मीनमोऽस्तु ते भक्तिप्रिये भक्तिगम्ये महालक्ष्मी नमोस्तु ते स्तोत्रप्रिये ये रमे रामे महालक्ष्मी नमोस्तु ते प्रिये देवी महालक्ष्मी नमोस्तु ते गङ्गाप्रिये शुद्धरूपे महालक्ष्मी नमोस्तु ते विश्वभर्त्रि विश्वमूर्ते महालक्ष्मी नमोस्तु ते कृष्णप्रिये कृष्णरूपे महालक्ष्मी नमोस्तु ते गीतरूपे रागमूर्ते महालक्ष्मी नमोस्तु ते सावित्री सावित्री महालक्ष्मी नमोस्तु ते गायत्री ब्रह्मगायत्री महालक्ष्मी नमोस्तु ते ब्राह्मी सरस्वती देवी महालक्ष्मी नमोस्तु ते शुकपालिनी शुद्धाङ्गी महालक्ष्मी नमोस्तु ते वीणाधरस्तोत्रगम्ये महालक्ष्मी नमोस्तु ते प्राज्ञवन्द्ये महालक्ष्मी नमोस्तु ते ारङ्गी महालक्ष्मी नमोस्तु ते महालक्ष्मी नमोस्तुते ते दिव्यशक्ति महाशक्ति महालक्ष्मी नमोऽस्तु ते नृत्तप्रिये नृत्तलक्ष्मी महालक्ष्मीनमोस्तु ते चतुष्षष्टिकलारूपे महालक्ष्मीनमोऽस्तु ते सर्वमङ्गलसम्पूर्णे महालक्ष्मीनमोस्तु ते दिव्यगन्धाङ्गरागाङ्गी महालक्ष्मीनमोऽस्तु ते मुक्तिदेमुक्तिदेहस्ते महालक्ष्मीनमोऽस्तु ते यज्ञसारार्थशुद्धाङ्गी महालक्ष्मीनमोऽस्तु ते ஸ்ரீ வைபவலக்ஷ்மி அர்ச்சனா சமாப்தா அனைவரும் தினமுமே இந்த பாராயணம் செய்யலாம் அல்லது செவ்வாய் வெள்ளிக்கிழமைகளில் பண்டிகை தினங்களில் பாராயணம் செய்யலாம் அல்லது இருபத்தோரு வெள்ளிக்கிழமை வைபவலட்சுமி இந்த ஸ்தோத்திரத்தை பாராயணம் செய்ய அனைத்து சங்கடங்களும் நீங்கும் சக்கல ஐஸ்வர்யங்களையும் தருவாள் வைபவலட்சுமி திருமண தடை நீங்கும் வியாபாரத்தில் முன்னேற்றம் ஏற்படும் கல்வியில் சிறந்து விளங்கலாம் செல்வ செழிப்பை பெறலாம் மன நிம்மதி அடைய முடியாமல் வரும் எந்த துக்கத்தையும் போக்கடிப்பதற்கு இது ஒரு சிறந்த ஸ்தோத்திரம் அதனால் நாம் இந்த அற்புதமான தினத்தில் இந்த ஸ்தோத்திரத்தை பாராயணம் செய்து சகல சௌபாகியமும் பெறுவோம் ஸ்ரீ மகாலட்சுமி தாயார் திருவடிகளை சரணம் நமஸ்காரம்